श्री श्रीदीपलक्ष्मीस्तवम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्याम् अगाधसम्पूर्णसरस्समाने गोसर्पिशापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिधात्रीं सौधादिसर्वाङ्गणशोभमानां भोदीपलक्ष्मीप्रतिथं यशोमे प्रदेहि माङ्गल्यमोघशीले भर्तृप्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्यनुकम्पया मां यान्तर्बहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा ह्यनन्यकामे हृदये विभातु भोदीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्रांश्च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारीपठेत्तु या सर्वसौभाग्ययुक्ता स्यालक्ष्म्यनुग्रहतः सदा शरीरारोग्यमैश्वर्यम् अरिपक्षक्षयः सुखम् देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभम् इति श्रीदीपलक्ष्मीस्तवम् श्रीदीपलक्ष्मीस्तोत्रं दीपस्त्वमेव जगतां दयिता रुचिस्ते दीर्घं तमः प्रतिनिवृत्यमितं युवाभ्यां स्तव्यं स्तव प्रियमतः शरणोक् स्तोतुं भवन्तमभिलष्यति जन्तुरेशः दीपः पापहरो पापहरोन्नृणाम् दीप आपन्निवारकः दीपो विधत्ते सुकृतिम् दीपः सम्पत्प्रदायकः देवानां तुष्टिदो दीपः पितॄणाम् प्रीतिदायकः दीपज्योतिः परं ब्रह्मा जनार्दनः दीपो हरतु मे पापं सन्ध्यादीप नमोऽस्तु ते फलश्रुति या पतिव्रता लोके गृहे दीपं तु पूरयेत् दीपप्रदक्षिणं कुर्यात् सा भवेद्वै सुमङ्गला इति श्रीदीपलक्ष्मीस्तोत्रम्